सप्तहूतो भवते सप्तहूतो हवैनामैषः वा एतं सप्तहूतं सन्तम् सप्तहोरेभ्यः चक्षते परोक्षेण परोक्षप्रियाय देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै षट्थकं भूतप्रत्यशृणोत् षड्भूतो भवत् षड्भूतो हवैनामैषः वा एतं षड्भूतं सन्तम् षड्भूतेत्याचक्षते परोक्षेण परोक्षप्रियाय देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै पञ्चमकं भूतप्रत्यशृणोत् स पञ्चभूतो भवत् पञ्चभूतो हवैनामैषः वा एवं पञ्चभूतं सन्तम् पञ्चभूतेत्याचक्षते परोक्षेण परोक्षप्रियाय देवाः आत्मन्नात्मन्नित्यामन्त्रयत तस्मै चतुर्थकं भूतप्रत्यशृणोत् चतुर्भूतो भवति चतुर्भूतो हवैनामैषः वा एतं चतुर्भूतं सन्तम् चतुर्भूतेत्याचक्षते परोक्षेण परोक्षप्रियाय देवाः ताब्रवीत् वै मेने तिष्ठं भूतप्रत्यश्रौषीः त्वयेनाख्याता इति तस्मान्वै नागश्चतुर्भूता इत्याचक्षते तस्मात् शुश्रूषपुत्रानागुभृत्यतमः नेतृष्ठो भृत्यतमः नेतृष्ठो ब्रह्मणो भवति य एवं वेद आत्मने नमः यच्चाकरो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गं ज्योतिषां ज्योतिरेकं तन्मे मनःशिवसङ्कल्पमस्तु येन कर्माण्यततो मनीषिणो यज्ञे गृह्णन्ति विदधेषु धीराः यदपूर्वं यक्षमन्तप्रजानां तन्मे मनःशिवसङ्कल्पमस्तु यत्प्रज्ञानमुच्चेतो विदित्यज्योतिरन्तरमुखं प्रजासो यस्मान्नर्वे किञ्चन कर्म क्रियते तन्मे मनःशिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्थायते सप्तमोऽधा तन्मे मनःशिवसङ्कल्पमस्तु यस्मिन् रजसामलिलोकुंसि यस्मिन् प्रतिष्ठिताः यस्मिन् चित्तकं सर्वमोतं प्रजानां तन्मे मनःशिवसङ्कल्पमस्तु ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोतिभिस्सीदसादनकृत्स्वाहा ॐ गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोतिभिस्सीदसादनकृत्स्वाहा ॐ गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोतिभिस्सीदसादनकृत्स्वाहा ॐ गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्वन्नोतिभिस्सीदसादनकृत्स्वाहा ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं कैलक्लीं यदक्षगच्छवृत्तरं न सकलक्लीं जगादिसूर्या सकलक्लीं सर्वं दरिद्रदेवशे गणपतये वरवरद सर्वजनमेव समानय स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गं कैलक्लीं यदक्षगच्छवृत्तरं न सकलक्लीं जगादिसूर्या
सर्वं तदिन्द्रदेवसे गणपतये वरवरद सर्वजनमे वशमानय स्वाहा नमो गिरिशाय च नमो गिरिष्टमाय च नमो प्रसाय च वामनाय च नमो बृहते च ऋषियसे च नमो वृद्धाय च संयुक्तये च नमो अग्नियाय च प्रथमाय च नमः चाजिराय च नमः शीघ्राय च नमो भून्याय च नमः संज्ञाय च नमः शोधस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पदल्भाय च नमो जगन्याय च बुद्धियाय च नमः सोभ्याय च प्रचयाय च नमो याम्याय च क्षेम्याय च नमो पूर्वज्ञाय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो कन्याय च रक्षाय च नमः शिवाय च प्रतिष्ठाय च नमः आश्रयाय च आश्रिताय च नमः शूराय च वरुणये च नमो अग्निने च वरुधिने च नमो ब्रह्मणे च कवचिने च नमः सुताय च सुरसेनाय च नमो दुर्गाय च हन्याय च नमो दिष्टवे च प्रभुषाय च नमो धूलाय च प्रणिताय च नमो निषङ्गिने च धीमते च नमः स्त्रीशे च वेदायुधने च नमः स्वायुधाय च सुखम्बने च नमः श्रुत्याय च पत्याय च नमः पाट्याय च दीप्याय च नमः सूर्याय च रस्याय च नमो नाभ्याय च वैष्णताय च नमः कूप्याय च वट्याय च नमो वश्याय च स्वाहा ॐ ह्रीं ॐ अवर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च तप्याय च नमो वाद्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः स्थाम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे पदाय च दूरे पदाय च नमो अनन्त्रे च हनीयसे च नमो ऋषेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च सुन्दराय च नमः दीप्याय च पूज्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आदायाय च आदाद्याय च नमः षष्ट्याय च प्रेम्याय च नमः स्निग्धाय च प्रभात्याय च नमः च प्रत्याय च नमः किंशिलाय च क्षयनाय च नमः कपटिने च पुनस्ते च नमो गोष्ठाय च विद्याय च केशाय च नमः काट्याय च कर्परेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पांसव्याय च तस्याय च नमः शिष्टाय च हत्याय च नमो लोभ्याय च ओलभ्याय च नमः पूर्व्याय च सूर्याय च नमः पर्याय च परमशव्याय च नमो प्रखिलते च नमः आखिलते च प्रखिलते च नमो अखिलेभ्यो देवानां हृदयेभ्यो नमो दक्षिणकेभ्यो देवानां हृदयेभ्यो नमो दक्षिणकेभ्यो देवानां हृदयेभ्यो नमः हृदयेभ्यो देवानां हृदयेभ्यो नमः हृदयेभ्यो देवानां हृदयेभ्यो ॐ ह्रीं ह्रौं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योन्मुक्षीयमामृता स्वाहा ॐ ह्रीं ह्रौं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः स्वाहा ॐ ह्रीं ह्रौं अग्निश्च मे धर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथ्वी च मे गतिश्च मे दतिश्च मे द्योश्च मे शक्परिरङ्गुलयोधिश्च मे यज्ञेन कल्पन्ताम् साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे व्रतञ्च मे अहोरात्रयोर्नित्याग्रसन्तरे च मे यज्ञेन कल्पेतां स्वाहा ॐ ह्रीं ॐ ह्रीं ॐ यज्ञर्तनर्तवर्णिनो विशल्यो मानवाविमुरा महेशन्नस्य च आहुरस्य शङ्करि स्वाहा ॐ ह्रीं ॐ याते हेतर्मेनुष्टमहस्ते भूव हेतनो प्रयास्वान् विश्वस्तु वयक्ष्मया परिभुजा स्वाहा ॐ ह्रीं ॐ नमस्ते स्वायुधाय अनाथाय विष्णवे उभाभ्यामुदते नमो बाहुभ्यां नमो स्वाहा ॐ ह्रीं ॐ परिते कर्मणो हेतुरस्मान् रक्त विश्वतः अथो यशस्तवारे अस्मते स्वाहा